काशी पंचकम मनो निवृत्तिः परमोपशान्तिः सा तीर्थवर्या मणिकर्णिका च मनो निवृत्तिः परमोपशान्तिः सा तीर्थवर्या मणिकर्णिका च ज्ञानप्रवाह विमलादिगंगा ज्ञानप्रवाह विमलादिगंगा साकाशिकाहं निजबोधरूपा साकाशिकाहं निजबोधरूपा मनो निवृत्ति परमोपशान्तिः सा तीर्थवर्या मणिकर्णिका च यस्यामिदं कल्पितमिन्द्रजालं चराचरं भाति मनोविलासं यस्यामिदं कल्पितमिन्द्रजालं चराचरं भाति मनोविलासं सच्चित्सुखैका परमात्मरूपा सच्चित्सुखैका परमात्मरूपा साकाशिकाहं निजबोधरूपा साकाशिकाहं निजबोधरूपा मनो निवृत्तिः परमोपशान्तिः सा तीर्थवर्या मणिकर्णिका च कोशेषु पञ्चस्वधिराजमाना बुद्धिर्भवानी प्रतिदेहगेहं कोशेषु पञ्चस्वधिराजमाना बुद्धिर्भवानी प्रतिदेहगेहं साक्षी शिवः सर्वगतोऽन्तरात्मा साक्षी शिवः सर्वगतोऽन्तरात्मा साकाशिकाहं निजबोधरूपा साकाशिकाहं निजबोधरूपा मनो निवृत्ति परमोपशान्तिः सा तीर्थवर्या मणिकर्णिका च काश्यां हि काशते काशी काशी सर्वप्रकाशिका सा काशी विदिता येन तेन प्राप्ता हि काशिका काशीक्षेत्रं शरीरं त्रिभुवनजननी व्यापिनी ज्ञानगंगा भक्तिश्रद्धा गयेयं निजगुरुचरणध्यानयोगः प्रयागः विश्वेशोयं तुरीयः सकलजनमनःसाक्षिभूतोऽन्तरात्मा देहे सर्वं मदीये यदि वसति पुनस्तीर्थमन्यत् किमस्ति मनो निवृत्तिः परमोपशान्तिः सा तीर्थवर्या मणिकर्णिका च ज्ञानप्रवाह विमलादिगंगा ज्ञानप्रवाह विमलादिगंगा साकाशिकाहं निजबोधरूपा साकाशिकाहं निजबोधरूपा मनो निवृत्तिः परमोपशान्तिः सा तीर्थवर्या मणिकर्णिका च
सा तीर्थवर्या मणिकर्णिका च सा तीर्थवर्या मणिकर्णिका च।